ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीरङ्गनाथ अष्टकम्। आनन्दरूपे निजबोधरूपे ब्रह्मस्वरूपे श्रुतिमूर्तिरूपे शशाङ्गरूपे रमणीयरूपे श्रीरङ्गरूपे रमदां मनो मे। कावेरीतीरे करुणाविलोले मन्दारमूले घृतचारुकेले दैत्यान्तकाले अखिललोकलीले श्रीरङ्गलीले रमदां मनो मे। लक्ष्मीनिवासे जगतां निवासे हृत्पद्मवासे रविबिम्बवासे कृपानिवासे गुणबृन्दवासे श्रीरङ्गवासे रमदां मनो मे। ब्रह्मादिवन्द्ये जगतेकवन्द्ये मुकुन्दवन्द्ये सुरनाथवन्द्ये व्यासादिवन्द्ये सनकादिवन्द्ये श्रीरङ्गवन्द्ये रमदां मनो मे। ब्रह्मादिराजे गरुडादिराजे वैकुण्ठराजे सुरराजराजे त्रैलोक्यराजे अखिललोकराजे श्रीरङ्गराजे रमदां मनो मे। अमोघमुद्रे परिपूर्णनिद्रे श्रीयोगनिद्रे ससमुद्रनिद्रे श्रितैकभद्रे जगदेकनिद्रे श्रीरङ्गभद्रे रमदां मनो मे। षच्चित्रशायी भुजगेन्द्रशायी नन्दाङ्कशायी कमलाङ्कशायी क्षीराब्धिशायी वटपत्रशायी श्रीरङ्गशायी रमदां मनो मे। इदं हि रङ्गं त्यजतामिहाङ्कं पुनर्न चाङ्गं यदि चाङ्गमेति पाणौ रताङ्गं शरणेऽम्बुकाङ्गं याने विहङ्गं शयने भुजङ्गम्। नीलाम्बुवर्णे भुजपूर्णकर्णे कर्णान्तनेत्रे कमलाकलत्रे श्रीवल्लिरङ्गे जितमल्लरङ्गे श्रीरङ्गरङ्गे नमता नमामि। कर्मप्रभादे नरकप्रभादे भक्तिप्रभादे जगदादिघाते अनाथनाथे जगतेकनाथे श्रीरङ्गनाथे नमता नमामि। रङ्गाष्टकमिदं पुण्यं प्रातःकाले पठेन्नरः कोटिजन्मकृतं पापं तत्क्षणेन विनश्यति। इति श्रीरङ्गनाथाष्टकम्।